हरे कृष्णा सभी को। आज हमने थोड़ी देर पहले जो श्री नंद नंदाष्टकम सीखा है उसका कंप्लीट ऑडियो या वीडियो मैं अपलोड करके आपको ग्रुप में शेयर कर दूँ। हरे कृष्णा, हरि बोल। श्री नंद नंदनाष्टकम सुचारु वक्त्रमण्डलं सुकर्णरत्नकुण्डलम् सुचर्चिताङ्गचन्दनं नमामि नन्दनन्दनम् सुदीर्घनेत्रपङ्कजं शिखिशिखण्डमूर्धजम् अनन्तकोटिमोहनं नमामि नन्दनन्दनम् सुनासिकाग्रमौक्तिकं स्वच्छदन्तपङ्क्तिकम् नवाम्बुदाङ्गचिक्कणं नमामि नन्दनन्दनम् करेण वेणुरञ्जितं गतिकरीन्द्रगञ्जितं दुकूलपीतशोभनं नमामि नन्दनन्दनम् त्रिभङ्गदेहसुन्दरं नखद्युति सुधाकरम् अमूल्यरत्नभूषणं नमामि नन्दनन्दनम् सुगन्ध अङ्गसौरभं उरोविराजिकौस्तुभम् स्फुरत् श्रीवत्सलाञ्छनं नमामि नन्दनन्दनम् वृन्दावन सुनागरं विलासनुगवाससम् सुरेन्द्रगर्वमोचनं नमामि नन्दनन्दनम् व्रजाङ्गना सुनायकं सदा सुखप्रदायकम् जगन्मन प्रलोभनं नमामि नन्दनन्दनम् श्रीनन्दनन्दनाष्टकं पठेद्य श्रद्धयान्वितः तरेत् भवाब्धिदुस्तरं लभेत्तदङ्घ्रियुक्तकम् इति श्रीनन्दनन्दनाष्टकं सम्पूर्णम्। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा।